नमः सर्वेभ्यः। मम नाम डॉक्टर अल्लाडी मोहनः। अहं तिरुपति नगरे श्री वेंकटेश्वर वैद्य विज्ञान संस्थाया मेडिसिन विभागस्य अध्यक्षः आचार्यः एव। संस्कृत भारती आंध्र प्रदेशः संस्कृत भाषा दिनोत्सवस्य कार्यक्रमस्य आयोजनम् अतीव मुदावः। यद्यपि अहं संस्कृत पंडितः नास्मि, अस्मि च कश्चित् वैद्यः, तथापि संस्कृत भाषाभिमानी, संस्कृत भाषा प्रेमी अहम्। अस्मिन् सन्दर्भे अहं कांश्चन विषयान् भवतां पुरतः उपस्थापयितुम् इच्छामि। संस्कृतमेव संस्कृतिः। अस्माकं भारतीया संस्कृतिः संस्कृताश्रिता अस्ति। संस्कृत भाषायाः जनसामान्येषु दैनन्दिन व्यावहारिक भाषारूपेण परिणमनम् अवश्यम्। लोके कश्चन अपवादः अस्ति। संस्कृतं कठिनं, तत् एकस्य वर्गस्य कृते एव अस्माकं नास्ति इति। इदम् असत्यम्। संस्कृतं न कठिनं, किन्तु अत्यन्तं सुलभम्। समीपं गच्छामः चेत् माता इव संस्कृतम् अस्मान् पालयति, पोषयति, लालयति च। संस्कृतं न कठिनं न वामृतम्, अपि च जीवन्ती अमृतभाषा इति भावनायाः समाजे जागरणं समयोचितः प्रशंसनीयश्च वर्तते। संस्कृतभाषायाः महत्त्वं वर्णयितुं न शक्यते। अतः प्रतिदिनमपि भवन्तः केन केन प्रकारेण संस्कृतभाषायामेव परस्परं व्यवहरन्तः भाग्यवन्तो भवन्तु इति आशाश्च। एतस्मिन् सन्दर्भे आयोजकानां कृते अभिनन्दनपूर्वकान् मम प्रणमान् समर्पयामि। धन्यवादान् व्याहृत्य विरमामि। नमस्कारः। जयतु संस्कृतं, जयतु भारतम्। स्वस्ति।